श्री हयग्रीव संपदास्तोत्रम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनम् नरम् मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदम् पुण्यम् हयग्रीवपदाङ्कितम् वादिराजयति प्रोक्तम् पठताम् सम्पदाम् पदम्। श्री हयग्रीव पञ्जरम्। अथ कल्पम् प्रवक्ष्यामि हयग्रीवस्य पञ्जरम् यस्य विज्ञानमात्रेण वाणी गङ्गेव निःसरेत्। शुद्धस्फटिकसङ्काशम् तुषाराचलसन्निभम् श्वेतपर्वतसङ्काश चन्द्रमण्डलमध्यगम् चतुर्भुजमुदाराङ्गम् पुण्डरीकायतेक्षणम् शङ्खचक्रधरम् देवम् किरीटमकुटोज्ज्वलम् कौस्तुभोद्भासितोरस्कम् वनमाला विराजितम् पीताम्बरधरम् देवम् श्रीवत्साङ्कितवक्षसम् मुख्यहस्तद्वयेनैव ज्ञानमुद्राक्षपुस्तकम् धारयन्तम् हयग्रीवम् ध्यायेदिष्टार्थसिद्धये। ओङ्कारोद्गीतरूपाय ऋग्यजुस्साममूर्तये नमोऽस्तु देवदेवाय वाञ्छितार्थप्रदायिने। अज्ञानतिमिरम् छिन्धि ज्ञानम् चाशु प्रयच्छ मे। देहि मे देवदेवेश हयशीर्ष नमोऽस्तु ते। भूतप्रेतपिशाचादीन् छिन्धि देव जनार्दन ज्वरादीन् निखिलान् रोगान् नाशयाशु रमापते। दारिद्र्यम् सकलम् छिन्धि कुरु सौभाग्यभाजनम् शत्रून्नाशाय मे देव हयशीर्ष नमोऽस्तु ते। मेधाम् प्रज्ञाम् बलम् विद्याम् सम्पदम् पुत्रपौत्रकम् देहि मे देवदेवेश हयशीर्ष नमोऽस्तु ते। कार्कोटकमुखान् सर्पान् विषादीन् विलयम् नय अमृतम् कुरु मे देव हयशीर्ष नमोऽस्तु ते। स्त्रीवश्यम् जनवश्यम् च राजवश्यम् परात्परम् कुरु देवाङ्गनावृन्द सेव्यमानपदाम्बुज। हंसाय परमेशाय चन्द्रमण्डलवासिने नमो हयोत्तमाङ्गाय वाञ्छितार्थप्रदायिने। ऋग्यजुस्सामरूपाय ऋताय महते नमः। ऋक्षेशबिन्दुमध्यस्थ राजीवासनभाजिने वेदवेदान्तवेद्याय वेदाहरणकर्मणे सत्त्वासत्त्वमहामोह भेदिने ब्रह्मणे नमः। प्रज्ञानदायिने नित्यम् भजताम् भावितात्मनाम् प्रणवोद्गीतवपुषे प्रणतिम् प्रतिपादये। मन्दारकुन्दस्फटिकमहनीयोरुवर्चसे मनीषाप्रददेवाय महाश्वशिरसे नमः। इति 12 मन्त्रेण नमस्कुर्याज्जनार्दनम् प्रातः प्रसन्नवदनम् पूर्वाचार्याभिवन्दितम्।